स्ट्रैट करेक्ट ये रेले बात कर दे ओके कृतमस्यजोने कृतेन श्रुतो कृतं वस्तधाम कृतं वृषभवक्षभव्यम् कृतस्तानं समर्पयामि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। श्री महालिंगेश्वराय नमः। शुद्धोदकस्तां समर्पयामि। शर्करया स्तपयिष्ये। स्वादोपमस्तदिव्याय जन्मने स्वादुरिन्द्राय सुहवीराम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुवान्मदाभ्यः। श्री महालिंगेश्वराय नमः। शर्करास्तां समर्पयामि। शर्करास्तानान्तरे शुद्धोदकेन स्तपयिष्ये। सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शुद्धोदकस्तां समर्पयामि। शुद्धोदकस्तानान्तरे फलेन स्तपयिष्ये। अफला
पुष्पायाश्च पुष्पिणेः बृहस्पतिर्प्रसोदास्तारां जन्तं हसः यथा न सुभया सुयथा न सुफला सुते सुहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमान् पदाभ्यः ऋतायते मधुक्षरन्ति सिन्धवः माभ्येर्नः सन्तोषते मधुनक्तमुतोषधो मधुमत्पार्थिवं व्रजाः मधुभ्योरस्तुनः पितान् मधुमान् नो वनस्पतिर्मधुमान् अस्तु सूर्याः माभ्येर्जातो भवन्तु नः दुराधर्षान् नित्यपुष्टान् करीक्षिणीम् ईश्वरीं सर्वभूतानां तामिहो बह्वये श्रियम् परायणे पूर्वारोहन्तु पुष्पिणीः गदाश्च पुण्डरीकाणि समुद्रस्य गृहाणि मे ॐ या फलिनेत्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिर्प्रसोदास्तानां जन्तं हसः बृहस्पतिर्प्रसोदास्तानां जन्तं हसः शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्कान्तं नागयज्ञोपवेतनं व्याघ्रधर्मोत्तरेणं दवरण्यमभयप्रदं कमण्डलं वक्षसूत्राभ्यामन्वितं शूलपाणिनं ज्वलन्तं पिङ्गलाराजिता उद्योतधारिणम् अमृतेनावृतं हृष्टमुपादेहार्थधारिणं दिव्यसिंहासनासेनं दिव्यभोगसमन्वितं दिव्यैरासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा सम्यक्ततो यजनमादधेत् आराधितो मनुष्येस्तं सिद्धेते वासुराद्भिः आराधयामि भक्त्या ब्राह्मणग्रहाणमहेश्वर अग्निकाकर्षिः अघोरघोराश्चेतिवीरशक्तयः चकारश्चेतिकीलकं श्रीरुद्रो देवता रुद्रप्रेत्याख्यान्यासे नियोगः अथातो रुद्रस्यार्चनाभिषेकविधिं व्याख्यास्यामः उदित एव तीर्थे स्नात्वा देत्या श्रुतिप्रयतो ब्रह्मचारी शुक्लवासाः तस्य दक्षिणाप्रत्यग्देशे तन्मुखं स्थित्वा आत्मनिदेवता स्थापयेत् ॐ प्रजन्ये ब्रह्मा तिष्ठतो पादयो विष्णुस्तिष्ठतो हस्तयो हरस्तिष्ठतो बाह्वोऽन्दस्तिष्ठतो जठरेऽग्निस्तिष्ठतो हृदये शिवस्तिष्ठतो कण्ठे वसवस्तिष्ठन्तो वक्टे सरस्वती तिष्ठतो नासिकयोर्वायुस्तिष्ठतो नयनयोश्चन्द्रादित्यो तिष्ठेताम् कर्णयोरश्विनो तिष्ठेताम् रुद्रास्तिष्ठन्तो मूर्ध्यादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायां वामदेव तिष्ठतो पृष्ठे विनायके तिष्ठतो पुरतः शूले तिष्ठतो पार्श्वयो शिवाशङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतो ततो बहिः सर्वतो निर्मादाबादा परिवृतस्तिष्ठतो सर्वाङ्गेषु सर्वा देवता यथार्थां तिष्ठन्तो मां रक्षन्तो यजमानं रक्षन्तो अग्निर्मे वायुश्रुतः वाग्हृदये हृदयं मये अहममृते अमृतं
मे रेतसश्चिताः रेतो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणे पृथिवी मे शरीरे श्रिता शरीरकं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणे ओषधि वनस्पतयो मे लोमतिष्ठिताः हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणे इन्द्रो मे बले श्रितः पदकं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणे पर्जन्यो मे मूर्ध्निश्रितः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणे ईशानो मे मन्यं श्रितः मन्यहृदये हृदयं मयि अहमृते अमृतं ब्रह्मणे आत्मा आत्मनिश्चितः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणे पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनरागोदमाहारात् वैश्वानरो रश्मिभिर्वावधानः अन्धस्तिष्ठत्वपदस्य गौराः आराधितो मनुष्येस्तं सिद्धे देवासुराभिः आराधयिष्ये भक्त्या ताम्बाङ्गः नमहेश्वरा आत्मा वहन्तु हर्यस्तजेतदश्वेतेरश्वैः साकेतमद्भिः वाताजैर्बलवद्भिर्मनोजवैराजाहि शीघ्रं मम हव्याय शर्वो ईशानवाहयामि उत्तरदष्टण्डेश्वराय नमः भूर्भुवस्वः स्वामिन् सर्वजगन्नाथाय पूजावसानकं तावत्त्वं वेदभावेन लिङ्गेऽस्मिन् समितिं कुरु सुप्रसन्नो भव वरदो भव सद्यो जातं प्रपद्यामीत्यासनं समर्पयामि सद्यो जाताय वै नमो नमैत्यावाहयामि भवे भवेनात्र भवे भवस्भवामिति वाक्यं समर्पयामि भवोद्भवाय विद्यभ्यं समर्पयामि वामदेवाय नमः समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि रुद्राय नमः आभरणं समर्पयामि कालाय नमः गन्धं समर्पयामि कलविकर्णाय नमः तिलाक्षरान् समर्पयामि बलविकर्णाय नमः बिल्वपत्रं समर्पयामि धूपमाघ्रापयामि बलक्रमादानदीपं दर्शयामि सर्वभूतदमनाय नमः काले नैवेद्यं समर्पयामि मनोन्मनाय नमः ताम्बूलं समर्पयामि ज्योतिर्मयाय नमः नीराजनं समर्पयामि विश्वतश्चक्षरतिमन्त्रपुष्पं समर्पयामि प्रदक्षिणनमस्कारान् समर्पयामि अर्कदम्बरपुन्नागनन्द्यावर्तञ्जवाकरी द्रोणपुष्पाणि दात्तये ॐ भवाय देवाय नमः ॐ शर्वाय देवाय नमः ॐ ईशानाय देवाय नमः ॐ पशुपतये देवाय नमः ॐ उग्राय देवाय नमः ॐ रुद्राय देवाय नमः ॐ भीमाय देवाय नमः ॐ महते देवाय नमः ॐ भवस्य देवस्य पत्ये नमः ॐ सर्वस्य देवस्य पत्ये नमः ॐ ईशानस्य देवस्य पत्ये नमः ॐ पशुपतेर्देवस्य पत्ये नमः ॐ उग्रस्य देवस्य पत्ये नमः ॐ रुद्रस्य देवस्य पत्ये नमः ॐ भीमस्य देवस्य पत्ये नमः ॐ महतो देवस्य तर्पयामि ॐ ईशानस्य देवस्य पत्ये तर्पयामि ॐ पशुपतेर्देवस्य पत्ये तर्पयामि ॐ उग्रस्य देवस्य पत्ये तर्पयामि ॐ रुद्रस्य देवस्य पत्ये तर्पयामि ॐ भीमस्य देवस्य पत्ये तर्पयामि ॐ महतो देवस्य पत्ये तर्पयामि ॐ अघोरेभ्यो घटोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते तद्दुर्गरूपेभ्यः विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ अथैतामाषामाशास्ते आशास्ते नियतमादोऽसौ आयुराशास्ते सुप्रजास्तमाशास्ते राजस्पोषमाशास्ते सदा तपनस्यामाशास्ते उत्तरां देवयज्ञामाशे तदध्यात् तदस्मै देवारासन्दां तदर्घ्यर्देवो देवेभ्यो वरदे
च एतञ्च उभयतनोऽप्याव पृथिवी अगम्भसस्पादाम् इह कवित्वामस्येतञ्च नमो देवेभ्यः अते तस्य मोद्मे हिरण्यकलशोदकेन तन्ततम् तारामभिषिञ्चेत् तद्धामधुना सर्पिषा वयसा आम्रसे क्षुरतेन वा नारिकेलकेन वा गन्धोदकेन वा पुष्पोदकेन वा फलोदकेन वा शुद्धोदकेन वा नमस्ते रुद्रमान्त्ये कालशावाकान् सर्वो वै रुद्रविदित्रिणो वाकान् अग्ना विष्णो सदोषदित्ये कालशावाकान् एकमेकं जपेत् सर्वेषां पारेषु पुनराराधनमुत्तराराधनमेतद्द्रविधानम् पापक्षयार्थे व्याधिविमोचनार्थे जीवितार्थे चिन्तितार्थे विजयार्थे श्रीकामः शान्तिकामः पुष्टिकामः तुष्टिकामो विघ्नकामः आयुष्यकामः आरोग्यकामः प्रजाकामो मोक्षान्ते च कुर्यात् एवं कुर्वन्नाचार्याय दक्षिणां दद्यात् सवत्साः सवयसस्मरणभरणभूषिताः ऋषभैकादशस्तनाभे एकाङ्गां दद्यात् एकादश ब्राह्मणान् भोजयेत् अश्वमेधकृतसहस्रस्य फलमाप्नोतीत्याचार्यः भगवान् बोधाय नः देवं यत्कुरुते नित्यं सर्वपापैः प्रमुच्यते सर्वान् कामनमाप्नोति शिवसा युज्यमाव्रयात् ॐ ओमस्य रुद्रस्य प्रश्नस्य अघोरषे अवतारणक्षन्दः सङ्घर्षणमादित्या परमपुरुषे स रुद्रो देवता अग्निप्रसुतनमाया विष्टिकायागं यथारुद्रे विनियोगः सकलस्य रुद्राध्यायस्य परमेष्ठे विषये एकाग्रयत्रे छन्दः यस्रोष्टभः यस्रग्रन्थयः सन्तानुष्टमोत्ते जगत्यो श्रीरुद्रो देवता समस्तपापक्षयार्थे भाविकेश्वरप्रीत्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठिकाभ्यां नमः ॐ दशपूर्णमासात्मने तद्गतिभ्यां नमः
Namo
Because
Thank you.
Yeah.
नमो
Just
Thank you.
यार
आयतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति यो वायागायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति तपन्नपामायतनम् आयतनवान् भवति योमश्यतपद आयतनं वेद आयतनवान् भवति आपो वै अमुष्यतपद आयतनम् आयतनवान् भवति य एवं वेद योगामायतनं वेद आयतनवान् भवति अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति भवे भवेनाति भवे भवत्समां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो मलविकरणाय नमो पराय नमो कलप्रभवाय नमः सर्वभूतगमनाय नमो मनोराय नमः अकालेभ्यो धकालेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो प्रदक्षसाधिरे नमो वयं वै श्रवणाय कुर्महे समेताभाङ्गमकामाय वशं रामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः पर्या
मूर्तिपवच्छाय भाषिताङ्गाय शम्भवे दक्षिणपदे पदे वामोहं वामगर्भाहं वामात्मा वामसंभवान् शरणागतवत्सल अन्यदाशरणं नास्ति
विश्वञ्चमे महश्चमे संविच्चमे ज्ञात्रञ्चमे सूक्ष्चमे प्रसूक्ष्चमे शीरञ्चमे रजश्चमे कृतञ्चमे कृतञ्चमे यक्ष्मञ्चमे नामयश्चमे दीवातश्चमे दीर्घायुक्तञ्चमे नमित्रञ्चमे भयञ्चमे सुगञ्चमे श्रेयञ्चमे सोषाचमे सुदिनञ्चमे सहस्रमयुगं पाशानुद्योमत्यायन्तमे तामेध्यस्य मायया सर्वानवयदामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युं मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः हेनान्येनाप्यायस्व सदा शिवो चतुर्मोर्योपश्याय भासिताङ्गाय शम्भवे सांगाय साधाय भूषणाय श्री महालिंगेश्वराय नमः गणपते नमः दुर्गा परमेश्वरी नमः नद्यादि परिवार देवताभ्यो नमः निधौ प्रातः पंचामृताभिषेक भूताभिषेक पुरस्कार शतरुद्रीय अखंड महारुद्राभिषेक कुंभाभिषेक पुरस्कार भस्मार्चना महापूजनेन भगवान सर्वात्मा क्षेत्र देवता श्री महालिंगेश्वर प्रियतम अच्युताय ಬ್ರಹ್ಮರ್ಪಣ ರಥೋತ್ಸವ ಆಗುವಾಗ ನಿಮಗೆ ಬ್ರಹ್ಮಾರ್ಪಣ ಮಾತ್ರ ಇರಲಿ ಮೂರು ಸಲ ನೀರು ಕುಡಿದು ಅಭ್ಯರ್ಥಿ ಕೃಷ್ಣವೇ ನಮಸ್ತೇ ನಮಃ शशिदामोनं पंचवक्त्रं त्रिनेत्रं शूलं वज्रं चहर्दं भाषुभयं दक्षभागे वहन्तं नादं भाषं जघण्टा मथवर्वदं साङ्कुशं वामभागे नानालङ्कारदीप्तः स्फटिकमणिनिभं पार्वतीशं नमामि साङ्गाय सायुधाय सवाहनाय हरिवाराय सर्वालङ्कारभूषिताय श्री महालिंगेश्वरस्वामिने नमः प्रार्थनां समर्पयामि श्रद्धां मेधां विश्वज्ञां विद्यां बुद्धिं श्रीमहायुषं देहि मे परमेश्वर श्रेष्ठगन्धधूपाद्वित्तरातीर्थं पुत्रांश मतिं धर्मे गतिं शुभां श्री महालिंगेश्वर स्वामिनः परमानुग्रहप्राप्तिरस्तु श्रेयः संपूर्ण पुष्पे गन्धधूपाद्वित्तं ददातिवित्तं पुत्रांश मतिं आगच्छामि संप्रतु आगच्छद्रमते जगतपुटिवन्दे पार्वती परमेश्वरमानं भवति सदाय संपूर्णा सन्तो महालिंगेश्वर स्वामिनः दिव्यानुग्रह प्राप्तिरस्तु श्रेयोस्तु श्रेयोस्तु श्रेयः तीर्थक